हरिः ॐ करोति रूपाणि रूपाणि करोति करोति रूपाणि जुहोति जुहोति रूपाणि करोति करोति रूपाणि जुहोति रूपाणि जुहोति जुहोति रूपाणि रूपाणि जुहोति रूपैर्जुहोति रूपाणि रूपाणि जुहोति रूपैः जुहोति रूपैर्जुहोति जुहोति रूपैरेवैव जुहोति रूपैर्जुहोति जुहोति रूपैरेव रूपैरेवैव रूपैरेवैनामेनामेव रूपैरेवैनाम् एवैनामेनामेवैवैनां सगं समेनामेवैवैनां समेनां सगं समेनामेनां समर्थयित्यर्थयति समेनामेवां समर्थयति समर्थयित्यर्थयति सगं समर्थयति तस्या अर्थयति सगं समर्थयति तस्याः अदर्धयति तस्याः अर्धयत्यर्थयति तस्याः उपोत्थायोपोत्थाय तस्याः अर्धयत्यर्थयति तस्याः उपोत्थाय तस्याः उपोत्थायोपोत्थाय तस्याः उपोत्थाय कर्णमुपोत्थाय तस्याः उपोत्थाय कर्णमुपोत्थाय कर्णमुपोत्थायोपोत्थायाः कर्णमुपोत्थायोपोत्थाय कर्णमा उपोत्थायोच्च उपोत्थायाः कर्णमा कर्णमा जपेदा कर्णमा जपेद अजपेदाः जपेदिडा इडे जपेदा जपेदिडा इडे जपेदिडारन्ते रन्त जपे इडे जपेदिडारन्ते इडरन्ते रन्त इडे रन्ते दिते रन्त इडा इडे सरस्वती रन्ते सरस्वती अदिते सरस्वती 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 प्रिये सरस्वती प्रिये सरस्वती प्रिये सरस्वती प्रिये प्रियसी प्रिये सरस्वती प्रिये प्रियसी प्रियसी महिमय प्रेयसी प्रियसी महिमय प्रेयसी महि विस्तुति महि प्रेयसी महि विस्तुति महिमय विस्तुत्येतान्येतानि विस्तुति महिमय विस्तुत्येतान्येतानि विस्तुत्येतानि तेद एतानि विस्तुत्येतानि ते विस्तुति एतानि तेद एतान्येतानि ते अग्नियेद एतान्येतानि ते अग्निये ते अग्निये नामानि नाम्यान्नग्निये ते अग्निये नामानि अग्निये नामानि नामानि सुकृतं नामान्यग्निये नामानि सुकृतं नामानि सुकृतं नामानि सुकृतं मा देवेषु मा सुकृतं मा देवेषु कृतमिति सुकृतं मा देवेषु मा देवेषु ब्रूतात् देवेषु मा देवेषु ब्रूतात् देवेषु भूतात् देवेषु भूतात् दिति भूतात् देवेषु भूतात् दिति भूतात् देवेभ्यः इति भूतादित्य देवेभ्यः इति देवेभ्य इति देवेभ्य एव देवेभ्य इति देवेभ्य एव देवेभ्यो देवेभ्य एव नमेव देवेभ्यो देवेभ्य एनमेनमा वेदयति वेदच्चेनमेनमा वेदयति आवेदयति वेदस्या वेदया आत्मन्यः वेदयति वेदयत्तन्मेनमेन वेदति वेदयत्यन्मेनम् अन्मेनमेनमन्ममेन देवान एनमन्मन्मेनं देवा एनं देवा एनमेनं देवा बुध्यन्ते देवाः एनमेनं वेदं देवा बुध्यन्ते बुध्यन्त देवा बुध्यन्ते इति बुध्यन्ते हरिः ॐ